विसोम इन्द्रते सविष्टधृष्टवागहि आत्वा वृणक्तिन्द्रियम् रजसो यो नरश्मिभिः इन्द्रविद्धरी वहतो प्रतिधृष्टसवसम् ऋषीणाञ्जस्त्वतीरुपयज्ञम् च मानुषाणाम् आदिष्टवृत्रहन् रथम् युक्ता ते ब्रह्मणा हरी अर्वाचीनम् सुते मनोग्रावा कृणोतु भग्नुना इममिन्द्रसुतम् विभज्येष्ठममर्त्यम् मदम् शुक्रस्य त्वाभ्यक्षरम् धारा ऋतस्य दादने इन्द्रायनो नमर्चतोक्थानि च ब्रवीतन सुतामत्सुरिन्द्रभोज्येष्ठम् नमस्य दासाः न किष्पद्रसीतरो हरि यदिन्द्रगच्छसे न किष्पानो मद्मना न किस्मस्व आनसे यजेकयद्विदयते वसुमर्ता यदासुषे ईशानो अप्रतिष्कुत इन्द्रो अङ्गा कदा मर्तमराधसम् पदाक्षुम्बामिव स्फुरत् कदा न स्वस्रभद्गिर इन्द्रो अङ्गा यच्छिद्धित्वा बहुभ्य आसुतावान् आविवासति उग्रम् तत्पत्यते सभ इन्द्रो अङ्गा स्वादो रिक्ताभिषोपतो मद्भः पिबन्ति गौर्याः या इन्द्रेण स यावरीर्वृष्टामदन्ति शोभसेवस्मीरणस्वराज्यम् तास्य पृषणायुभस्तोमम् श्रीणन्ति प्रश्नायः प्रिया इन्द्रस्य धेनवो वज्रम् हिन्वन्ति सायकम्बस्मीरणस्वराज्यम् तास्य नमसा सहस्रपर्यन्ति प्रचेतसः प्रधान्यस्य नस्तिरे पुरूणि पूर्वचित्तयेव स्मीरणस्वराज्यम् इन्द्रो दधी च अस्तभिर्वृत्राण्यप्रातिष्पुतः जघानपतीर्नव इच्छन्न स्वस्य यच्छिरः पर्वतेष्वपसृतम् तद्वीदच्छर्यणावति अत्राहघोरमन्वदनामत्नष्टुरबीज्यम् इत्थानन्द्रमासो गृहे को अद्ययुङ्क्ते धुरिगारुतस्य सिमीवतो भामिनो दुर्घणायून् आसन्नेषोन्भृत्सुसामजो भून्यलेषाम् भृत्या वृणधस्य जीवात् कयीषते दुज्यते को विभाय को वंसते सन्तमिन्द्रम् को अन्ति कस्तोकाजकयिभायोतराजेधिब्रवस्तन्वे एको जनाय को अग्निमीष्टे हविषा घृतेन सुताय जाता ऋतुभिर्ध्रुवेभिः कस्मै देवा आवहानासु होमकोमम् सते भीतिहोत्रस्तु देवः त्वमङ्गप्रशंसितो देवस्य विष्टमत्यम् न त्वदन्योमघवन्नस्ति मध्येन्द्रब्रवीमि देवचाः माते राधांसि मातभूतयो वसोऽस्मान् कदाचनादभरन् विश्वादनमुपमिमीहिमानुषवसो निदर्शनिभ्यः प्रजे शुम्भम् तेजनयो न सप्त योजामन् रुद्रस्य सूरवस्तुतम् सः रोदसीहि मरुतश्चक्रिरे वृधे वदन्ति वीराभिदधेषु कृष्णायः तमुक्षिरासो महिमानमासदधिरुद्रासो अधीचक्रिरे सदाः अर्चम् तो अर्कम् जनयन्त इन्द्रियमधिस्रजो दधिरे वृष्णीमातरः ओ मातरो यच्छुभयम् ते अन्यभिः तनोषु शुभ्रादधिरे विरुक्मतः बाधम् ते विश्वमभिमातिनमपवर्मान्येषामनोरीयते घृतम्
विजेभ्याजन्ते सुमघातरिष्टिभिः प्रत्यामयन्तो अच्युतादितोजसा मनोजुगो जन्मरुतो रथेष्वामृणम् राजासः पृषधीरयुग्ध्वम् प्रयद्रथेषु पृषधीरयुग्ध्वम् वाजे अद्रिम् मरुतो रम्भयन्तः उदारुणस्य विश्यन्ति धाराश्चर्मे बोधभिर्यन्तन्ति भूमा आवो वहन्त सप्तयो रघुष्यतो रघुवत्ता न प्रतीगातबाहुभिः श्रीजटाभरिरुभस्तदस्कृतम् मादयध्वम् वरतो मध्वो अन्धसः ते वर्धन्तस्वतमसो महित्पलानाकम् कस्तुरुचक्रिरे सदाः दष्टर्यद्धा भद्रगणम् वदच्युतम् वयोनसी जन्नति परिगिणिप्रिये शूराजिवेद्युयूधयो न जग्मयस्रवस्य वो न पृथनासु जेचिरे भयम् ते विश्वाभुवनामरुद्भ्यो राजानजिवस्तेटसम् दृशो नराः पष्टायद्भद्रम् सुकृतम् हिरण्ययम् सहस्रभृष्ट्यम् स्वभा अवर्तयत् धर्तरिन्द्रो नर्यपांसि कर्तवेहम् वृत्रम् निरपामोऽब्जदर्नवम् ऊर्ध्वम् नो नुद्रे पदम् तमोजसादादृहानम् चिद्विविदुर्विपर्वतम् धमनम् तो बाणम् मरुतः सुदानपोपदे सोमस्यरण्यानि चक्रिरे जिह्मन्नो रुद्रे वदन्तया दिशा सिञ्चन्नुत्सङ्गोतमाय कृष्णजे आगच्छन्ति मम सा चित्रभानवः कामम् विप्रस्य तर्पयन्त धामाभिः यावश्चर्म ददमानाय सन्ति त्रिधातो निधातुषे यच्छताधि अस्मभ्यन्तानि मनुतो वियम् करयम् नाधत्तवृणः सुवीरम् मरुतो यस्य हि क्षये बाधा दिवो विमहतः ससु गोपातमोजनाः विज्ञेर्वारिज्ञवाहसो विप्रस्य वामधीनाम् मरुतशृणुताहवम् उतभागस्य भागिनो न विप्रपदक्षत सगन्धागोपातिभ्रजे अस्य वीरस्य बर्हिणे सुतः सोमोदिभिष्टिषु उक्थम् मदश्च सस्यते अस्य श्रोषम् पाभुवो विश्वायश्चर्षणीरभि सूरम् विश्वसृषीर्षाः पूर्वीभिर्हिदाशिवसरद्भिर्मरुतो भयम् अभोभिश्चर्षणीनाम् सुभगस्य प्रायज्य वो मरुतो अस्तु मत्याः यस्य प्रयांसि वर्षस समानस्य वानरस्वेदस्य सत्यसमसः विदाकामस्य वेनतः योऽयम् तत्सत्यसमस आविष्कर्तमहित्वना विद्यता विद्युता रक्षाः गुहता गुह्यम् तमो वियात विश्वमत्रिणम् ज्योतिष्कर्ता यजस्मसि तत्पक्षतः प्रतमसो विरप्सिनो नानता अवीसुरारिजीषिणाः दुष्टतमासो नृतमासो अञ्जभिर्यानज्रे केचिदुस्राजी वस्त्रिभिः उपह्वरेषु यदचिध्वम् यजिम् वय इव मरुतः केनचित्पथा चोदन्ति कोशा उपवोरथेष्वाघृतमुक्षता मधुवर्णमच्चते प्रैणामज्मेषु विसुरेव रेजते भूमिर्यामेषु यद्धा युञ्जते शुभे ते क्रेलयोधुनयो भ्राजदृष्टयः स्वयम् माहित्वम् पानयन्त धूतायः स हि स्वदृक्कृडदस्वो युवागणो ओयायीशानस्तवीढीभिरावृतः असि सत्यरे न जावानेद्योऽस्याभिप्राविदाथा वृषाघनः विदुः प्रत्नस्य जन्मनावदामसि सोमस्य जिह्वा प्रतीकादिचक्षसा यदीमिन्द्रम् संयर्क्वानासदादिन्नामानि
सर्वाणि यज्ञियानि दधिरे श्रियसेकम् भानुभिः सम्येमिक्षिरेते रश्मिभिस्तरुक्माभिः सुखादयाः एवासीमन्तयुष्मिनो अभीरवो विद्रेभ्यस्य मारुतस्य धाम्नाः आविद्यन्मद्भिर्मरुतस्वर्गैरथेभिर्यादृष्टिमद्भिरस्तवर्णैः आवर्णिष्ठयानयुरावयो न पप्तता सुमायाः तेर्मेभिर्वरमाभिषङ्गैः शुभेकञ्जान्विरधतोर्भिरस्मैः रुक्मानचित्रस्वधीजीवान् पव्यारथस्य जङ्घनन्त भूमा श्रियेकम् वो अधीतनोषुवासीर्मेधावनाडक्रेणवन्त भूत्वा युष्मभ्यम् तम् मारुतस्तु जातास्तु विद्युम्नासो धनयन्ते अद्रिम् अहानि गृध्राः पर्यावागोरिमाम् धियम् वार्कार्याम् च देवीम् ब्रह्म गृह्णन्तो गोतमासो अर्कैरोद्भम् नो रुद्रवत्सदिम् विमध्यै एतत्यन्नयो जानमजेति सस्वर्भयन्मारुतो गोतमो वः पश्यन्निरण्यचक्रानयो दंष्ट्रान्विधावतो पराहून् एषास्यावो मरुतो न भद्रे प्रतिष्ठो भजिवाघतो न वाणी हस्तो भयद्रुहा सामनस्वधाङ्गभस्योः आनो भद्राः कृतावो यन्तु विश्वतो लब्धासो अपारीतासमुद्भिदाः देवानो यथा सगमिद्गृहे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानाम् भद्रासु भद्रर्वेजूयताम् देवानाम् रातिरभिनो निवर्तताम् देवानाम् सख्यमुपासेदिमाबलम् देवानाय प्रतीरन्तु जीवसे तान् पूर्वाया विविदाहोमहे वयम् भगवम् मित्रमतीतिम् दक्षमश्रिधम् अर्यमणम् वरुणम् सोममस्विना सरस्वतीनः सुभगामयस्करत् तन्नो वातो मयो भुवातु भेषजम् तन्माता पृथिवी तत्पितार्यौः तद्ग्रामाणः सोमसुतो मयो भुवस्तदश्विना धृणुतम् धृष्णा युवाम् तमीशानम् जगतस्तस्तु बृहस्पतिम् धियम् जन्ममवासे हूमहे भयम् ऊषा नो यथा वेद सामसद्वृधे रक्षिता वायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु प्रजादस्वा मरुतः प्रश्नीमातरस्व भय्यावानो विदधेषु जग्मायः अग्निजिह्वामनवस्सूरचक्षुषो विश्वेनो देवा अवसागमन्निह भद्रम् कर्णेभिः शृणुयामदेवा भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्पृष्टुवांसस्तनोभिर्व्यासेम देवहीतम् यदायुः शतमिन्द्र शरदो अन्ति देवा यत्रा नश्चक्रा जलसम् तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीर्षदादिर्गन्तोः अतीतिर्द्यौरतीतिरन्तरिक्षमतीतिर्माता सविता सपुत्रः विश्वे देवा अतीतिः पञ्चजना अतीतिर्जातमतीतिर्जनित्वम् युनीति नो वरुणो मित्रो न यतु विद्वान् अर्यमा देवैः सजोषाः ते इव स्वोपसवानास्ते अप्रमूरामहोभिः व्रता रक्षन्ते विश्वाहा ते अस्मभ्यम् सन्नायम् सन्नमृतामर्त्येभ्यः बाधमाना अपद्विषाः विनः पथः सुविदाय श्रियन्तीन्द्रो मरुताः पूषा भगो वञ्जासः उत नो धियो
स्वस्ति मदाः मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुरक्तमुदोषसो मधुमत्पार्थिवम् रजाः मधुज्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमान् सूर्याः माध्वीर्गावो भवन्तु नः शन्नो मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णोरुक्रमः त्वम् सोमप्रतीकितो मनीषा त्वम् रजिष्ठमनो नेषि पन्था प्रणीति पितरो न इन्दो देवेषु रत्नमभजन्त धीराः त्वम् सोमक्रतोभिः सुक्रतुर्भोस्त्वम् दक्षैः सुदक्षो विश्ववेदाः त्वम् मृडा मृडत्तेभिर्महित्वा जुम्नेभिर्जुम्य भवो निरक्षाः राज्ञो नु ते वरुणस्य व्रतानि गृहस्य भीरम् तव सोमधाम सुदिष्टमादिप्रियो न मित्रो रक्षाय्यो अर्यमेवासि सोम या ते धामानि दिव्या पृथिव्याम् या पर्वतेष्वोषधीष्वप्सु तेभिन्नो विश्वैः सुमना अहेलन् राजन् सोमप्रतिहव्यागृभाय त्वम् सोमादिरत्नदिस्त्वम् राजोदवृत्रः त्वम् भद्रो असि क्रतुः त्वम् च सोमनोपसो जीवातुम् नमरामहे प्रियस्तोत्रो वनस्पतिः त्वम् सोममहे भगन्तम् यो न ऋतायते दक्षम् दधासि जीवसे त्वन्नः सोम विश्वतो रक्षा राजन्नघायतः नरिष्ये त्वावतः सखाः सोमयास्ते मयो भुव भूतयः सन्ति दासुषे ताभिर्नो विकाभव इमम् यज्ञमिदम् वचो जुषाणमुपागहि सोमत्वम् नो वृधे भव सोमगीर्भिष्टा भजम् वर्धयामो वचो विदाः सुमृणीको नामीश यस्फानो अमीवाव सुमित्पुष्टिवर्धनः सुमित्रः सोमनो भव सोमनारन्धिनो हृदि गावो न यवसेष्वा पर्यायिवस्वभोग्ये यः सोमसख्ये तव रारणद्देवमत्याः तम् दक्षः सजते कविः पुरुष्याणो अभिधस्ते सोमनिपाक्यम् रसः सखासुसेव येधिनः आप्यायस्व समेतु ते विश्वतः सोमवृष्ण्यम् भवावाजस्य सङ्कथे आप्यायस्वमलिन्दमसोमविश्वेभिरंसुभिः भवानस्वश्रवस्तमः सखा वृधे सन्तेपयांसि समूयन्तु वाजाः संवृष्ण्याण्यभिमादिकाः आप्यायमानो अमृताय सोमनिविश्रवांस्युत्तमानि भिष्म याते धामानि हविषायजम् जिराते विश्वा परिभूरस्तु यज्ञम् अयस्मानः प्रतरानस्तु वीरो वीरः प्रचारासो मधुर्यान् सोमो धेनुम् सोमो अर्वन्तमासुम् सोमो वीरम् कर्मण्यम् ददाति साधन्यम् विदच्छम् समेयम् विदश्रवणम् यो ददातस्मै अषाढम् यत्सुकृतनासुमप्रिम् स्वर्णामप्साम् मृदनस्य गोपा हरेषु चाम् सुक्षितिम् सुस्रव सञ्जयम् धन्वामनो मदेव सोम त्वमिमा वोषधी सोमविश्वास्त्वमपो अजनयस्त्वङ्गाः त्वमाददम् सोर्वा अन्तरिक्षम् त्वम् ज्योतिषावितमो भवत्स देवेन नो मनसा देव सोमराजो
भागम् सहतावन्नभियुध्य मा त्वादनतीशीषे वीर्यस्योभयेभ्यः प्रतीचित्सारमिष्टौ एतावुत्या पुरसः केतुमत्र पूर्वे अर्धे रजसो भानुमञ्जरे निष्कृण्वाणा आयुधानीव धृष्णवः प्रतिकावो रोषेर्यन्ति मातराः उत भक्तन्नरुणा भानवोरुषा स्वायुजो अरुषीर्गायुक्षत अक्रन्नुषासो वयुनानि पूर्वसारुषन्तम् भानुमरुषीवशिश्रयोः अर्चम् दिनारीरवसो न वृष्टिभिस्तमानेन योजनेनापरावताः इषम् वहन्ति सुकृते सुदानवे विश्वेद हयजमानाय सुन्वते अधिपेषाम् दिवपदे धृतो दिवापोर्नुते वक्ष्रभुस्रे भवर्जहम् ज्योतिर्विश्वस्मै भुवनाय गृह्णवती गावो न बृहदम् उषा भक्तमाः प्रत्यर्चीरुषदस्य अजर्षिवितिष्ठते बाधते वृष्णमध्वम् स्वरण्डवेशो आविदशेष्वञ्जन् चित्रम् दिवो दुहिता भागमश्रेत् अतारिष्वतमस्वारभस्योडावुच्छन्ति वयुना कृणोति श्रियेषन्नो रस्मायते विभाति सुप्रतीकासौ मनसायाजीकः भास्वती नेत्री सोनृतानाम् दिवस्तमेभिहिता गोतमेभिः प्रजावतो नृपतो अश्वबुद्ध्यानुषोगो अग्रा उपमा शिवाजान् उषस्तवस्याम् निषदम् सुवीरम् दासप्रवर्गम् रयमश्वबुद्ध्यम् सुगङ्गशास्त्रवसाया विभासि वाजप्रसूता सुभगे बृहन्तम् विश्वानि देवी भुवनाभिचक्ष्या प्रतीति चक्षुरुर्भिया विभाति विश्वम् जीवम् चरसे बोधयन्ति विश्वस्य वाचमविदन्वनायोः पुनः पुनर्जायमाना पुराणी समानम् वर्णमभिसुम्भमाना स्वघ्नीव गृद्धर्विजामिनानामर्थश्च देवी जनयन्त्यायोः योन्वती दिवो अन्ताङ्गबोध्यपस्वदारम् धनुतर्यूयोति प्रमिलति मनुष्या युगानि योढाजारस्य चक्षसा विभाति वसून्न चित्रा सुभगा प्रधाना सिन्धर्नक्षोदावुर्विजाप्यस्वैत् अमीनति दैव्यानि व्रतानि सूर्यस्य चेतिरश्मिभर्दृशाना पुरस्तश्चित्रमाभरास्मभ्यम् वाजिनीवति येन तोकम् च तनयम् च धामहे उषो अद्येहगो मत्यस्वावति विभावरि रेवधस्मेऽव्योक्षसो नृतावति युक्ष्वा हि वाजिनी मत्यस्वाहारुणापूषः अथा नो विश्वासौ भगान्यावाह अस्मीना भक्तिरस्मदा गोमद्दस्राहिरण्यवत् अर्वाग्रथम् समानसानि यच्छतम् या मिथ्रा श्लोकमादिवोज्योतिर्जनाय चक्रतोः आनवोर्जम् वहदमश्विना युवाम् एह देवामायो भुवादस्राहिरण्यवर्तनी उषर्बुधो वहन्तु सोमापीतये अग्ने सोमाभिवम् सुमे सुषतम् रेषणाहवम् प्रतिसूक्तानि हर्यतम् भवतम् दासुषे मयाः अग्ने सोमायो अद्य वामिदम् वचः पर्यति तस्मै धत्तम् सुवीर्यङ्गभाम् पोषम् स्वस्यम् अग्ने सोमाय आहूतिम् यो वाम् दासाध्यविष्कृतिम् प्रजया सुवीर्यम् विश्वमाजुर्व्यश्नवत् अग्ने सोमाचेति तद्वीर्यम् भाग्यतमुष्णीतमवसम् प्रलिङ्गाः अवाच
ज्योतिरथम् वृषयस्य शेषो विन्दतम् ज्योतिरेकम् बहुभ्याः युपमेतानि दिविरोचनान्यग्निश्च सोमसक्रतु अधत्तम् युपम् सिन्धो ग्रभितस्तेन भज्यादग्नीषो मावमञ्जतम् गृभीतान् आन्यम् दिवो मातरिष्वाज भारामथ्नागन्यम् परिश्येनो अद्रेः अग्नीषो मा ब्रह्मणा वा वृधानो न यज्ञाय चक्रसुरलोकम् अग्नीषो मा हविषः प्रस्थितस्य वीतम् हर्यतम् मृडनाजुषेधा सुसर्माणास्त्वमसाहि भूतमसाधत्तम् यजमानाय संयोः यो अग्नीषो मा हविषा समर्याध्ये भद्रीका मनसा यो घृतेन तस्य व्रतम् रक्षणम् मातमम् रासो विसेचनाय महि सर्व यच्छतम् अग्नीषो मासवेदसा सहूतीमनतम् गिराः सन्देवत्रा बभूवधुः अग्नीषो मा वनेन भाग्यो वाम् घृतेन दाशति तस्मै दीतयतम् बृहत् अग्नीषो मा विमानीनो युवम् हव्याजुषोषतम् आयातमुपनश्च च अग्नीषो मा विवृतमर्वतो न आप्यायन्तामुश्रियाः व्यसूदाः अस्मे फलानि भगवत्सु दत्तम् कृतन्ना अध्वरम् सृष्टिमन्तम् इमाम् सोममर्हते जातवेदसे रसामिवसम्माहे मामनीषया भद्रायिणः प्रमादिरश्च संसज्जग्ने लक्ष्ये मारीषा माभयम् तव तस्मै त्वमायजसे ससाधत्य नर्वाक्षे जिदधाते सुबीजनम् सतूतावनैनामस्मात्यम् हतिरग्ने सख्ये मारीषा माभयम् तव सकेमत्वा समिधम् साधयासि यस्ते देवा हविरसञ्चाहूतम् त्वादित्या आवहताभ्यो पुष्पस्यग्ने सख्ये मारीषा माभयम् तव भरामेध्वम् प्रणवामा हवीम् शीते चिदयन्तः पर्वणा भयम् जीवतवे प्रतनम् साधयाधियोग्ने सख्ये मारीषा माभयम् तव विशाम् गोप अस्य चरन्ति चन्दवोऽद्विपच्चययुतचतुष्पदक्तुभिः चित्रप्रकेतवृषसो महा अस्यग्ने सख्ये मारीषा माभयम् तव त्वमद्भर्यऋतहोदाजिभूर्यः प्रसास्तापोता जनुषा पुरोहितः विश्वा विद्वान् आर्तिज्याधीरपुष्यस्यग्ने सख्ये मारीषा माभयम् तव यो विश्वतः सुप्रतीकः सजङ्गसि दूरे चित्सन्धनि दिवादिरोचसे रात्र्याश्चिदन्धो अतिदेववस्यस्यग्ने सख्ये मारीषा माभयम् तव पूर्वो देवा भवतु संहतो रथोऽस्माकम् संसो अभ्यस्तु दूढ्याः तदा जानीतोतपुष्यतामसोऽग्ने सख्ये मारीषा माभयम् तव वधैर्दुःशंसाम् अपदूढ्यो यहि दूरे भाजे अन्तिभागे चिदत्रिणाः अथा यज्ञाय गृणते सुरम् गृध्यग्ने सख्ये मारीषा माभयम् तव यदयुक्ता ऋडारोहिता रथे वातजूता वृषभस्येव ते रवाः आदिन्वसि वनिनो धूमकेतुनाग्ने सख्ये मारीषा माभयम् तव अधस्वनासुतमिभ्यः पदत्रिणा द्रक्षायत्ते यमसादो व्यस्थिरन् सुगन्धत्ते तावकेभ्यो रथेभ्योऽग्ने सख्ये मारीषा माभयम् तव
अयम् मित्रस्य वरुणस्य धाय देव जाताम् मरुताम् खेलो अद्भुतः मृळासु नो भूत्वेषाम् मनः पुनरग्ने सख्ये मारीषामाभयन्तव देवो देवानामसि मित्रो अद्भुतो वसुर्वसो नामसि चारुरध्वरे शर्मन् स्यामतव सप्रथस्तमेऽग्ने सख्ये मारीषामाभयम् तव तत्ते भद्रम् यत्समिद्धस्वेदमे सोमाहुतो जरजे मृळयत्तमः तथाधिरत्रम् द्रवीणम् च दाशुषेऽग्ने सख्ये मारीषामाभयम् तव यस्मै त्वम् सद्रविणो ददासो नागास्त्वमदिते सर्वदाता यम् भद्रेण समसा चोदयासि प्रजावताराधसा ते स्याम स त्वमग्ने सौभगत्वस्य विद्वानस्माकमायुः प्रतिरेण देव तन्नो मित्रो वरुणो मामहन्तामदेभिः सिन्धुः पृथिवी उदद्यौः भद्रन्नो अपि वादयमनाः हरिः द्वे विरूपे चरदस्वर्थे अन्यान्या वत्समुपधापयेते हरिरन्यस्याम् भवानि स्तुधावान् शुक्रो अन्यस्याम् ददृशे सुवर्चाः तथेमम् दष्टर्जनयम् जगद्भवदम् राजो युवतयो विभृत्रम् इक्मानीकम् स्वजातसम् जनेषु विरोचमानम् परीषीम् नयन्ति त्रीणि जाना परिभूषम् यस्य समुद्रजेकम् दिव्येकवत्सु पूर्वामनप्रतिशम् पार्थिवानामृतोन्मृताधद्विरधामनष्टु कयिमम् वो निन्यमाचीकेतवत्सो मातृर्जनयतस्वधाभिः भक्वीनाम् गर्भो अपसा उपस्थान् महान् कविर्निश्चरति स्वधावान् आविष्ट्यो वर्धते चारो रासु सिंहानामूर्ध्वस्त्वजातामुपस्थे उभे त्वष्टुर्बिभ्यतुर्जायमानात् प्रतीची सिंहम् प्रति जोषयेते उभे भद्रे जोषयेतेन मे नेगाभो नभास्रामुपदस्थुरेवैः सदक्षाणाम् दक्षापतिर्बभूभाग्यन्ति यम् दक्षिणतो हविर्भिः उद्यम् यमीति सविदेव बाहू उभे सितौ यतते भीमरिञ्जन् उच्छक्रमत्कामजते सिमस्मान्नवा मातृभ्योपसना जहाति स्वेषम् रूपम् क्रेणुतमुत्तरम् यत्संरञ्जानः सदानेगोभिरद्भिः कविर्बुद्धम् परीमर्मृज्यते धीः सा देवता समीतिर्बभूव गुरुते जयः पर्येति बुद्धम् विरोचमानम् महिषश्च धाम विश्वेभिरग्ने स्वयसोभिरिद्धो लब्धेभित्पायुभित्पायस्मान् धन्वान् श्रोतः कृणुते गातुमूर्म्यम् शुक्रैरोर्मिभिरभिरक्षरिक्षाम् विश्वासनानि जठरेषु धत्तेन्दर्नवासु जरति प्रसूषु देवानो अग्ने समिधा वृधानो रेवत्पामकस्रवसे विभाहि तन्ना मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्यौः स प्रत्नथा सहसा जायमानस्तद्यः काव्यानि बलधत्तविश्वाः आपस्तमित्रम् धिषणाजसाधन् देवा अग्निम् धारयन्द्रविनोदाम् सपूर्वायानि विदा कव्यदायोरिमाः प्रजाजनजन्मनूनाम् विपस्वदाचक्षसाद्यावपश्च देवा अग्निम् धारयन्द्रविनोदाम् नग्नीरम् प्रथमम् यज्ञसाधम् विसहारीराहूतमृजसानम्
पुरुवारपुष्टिर्विदद्धातुम् गणायाय स्वर्वित् विशाम् गोपाजाधिकारोदस्य देवा अग्निम् धारयन् रविनोदाम् तत्तोषाधावर्णमामेऽन्याने धापये देशिषुमेकम् समीची यवाक्षामा रुक्मा अन्तर्विभाति देवा अग्निम् धारयन् रविनोदाम् राजो बुद्धः सङ्गमनो वसूनाम् यज्ञस्य केतुर्मन्नसाधनो वेः अमृतत्वम् रक्षमाणाशयेनम् देवा अग्निम् धारयन् रविनोदाम् लोच पुरा च सदनम् रजीनाम् जातस्य जजायमानस्य रक्षाम् सदस्य गोपाम् भवतस्य भूरे देवा अग्निम् धारयन् रविनोदाम् द्रविणोदाद्रवीणतस्तुरस्य द्रविणोदास्तनरस्य प्रयम् सत् द्रविणोदा वीरवती विषन्ना द्रविणोदारासते दीर्घमायुः देवानो अग्ने समिधा विधानो रेवत्पावकश्रवसे विभाहि तन्ना मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उरज्यौः अपरश्वोऽसु जदघमग्ने सुषुभ्यारयम् अपरश्वोऽसु जदघम् सुक्षेत्रियासु गातुयावसूया च यजामहे अपनस्वोऽसु जदघम् प्रयद्भन्दिष्ठयेषाम् प्रास्माकासश्च सूरयाः अपनस्वोऽसु जदघम् प्रयत्ते अग्ने सूरयो जाये महिप्रदे वयम् अपनस्वोऽसु जदघम् प्रयदग्ने सहस्वतो विश्वतो यन्ति भानवाः अपनस्वोऽसु जदघम् समसि विश्वतो मुखविश्वतः परिभूरसि अपनस्वोऽसु जदघम् विषो नो विश्वतो मुखादीनावेव पानय अपनस्वोऽसु जदघम् सरः सिन्धोमिव नावजाति वर्षा स्वस्तये अपनस्वोऽसु जदघम् वैश्वानरस्य सुमतोऽस्यामराजाहिकम् भुवनानामभिश्रीः इतो जातो विश्वमिदम् विषष्टे वैश्वानरो जतते सूर्येण पृष्टो दिवि पृष्टो अग्निः पृथिव्याम् पृष्टो विश्वावोषधीराविवेश वैश्वानरस्य पृष्टो अग्निस्तनोदिवासरिणः पातु रक्तम् वैश्वानरतमतत् सत्यमस्त्वस्मान् राजो मघवानस्य जन्ताम् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदर्यौः जातमेदचेतुरवामसो मामराजी यतो निदाहादिमेदाः सनः पर्षदति दुर्गानि विश्वा नामेव सिन्धुम् दुरितात्यग्निः स्वयो वृषा वृष्णेभिस्तमो कामहो दिवः पृथिव्याश्च सम्राट् सतीनसत्त्वाहव्यो भरेषु मरुत्वान्नो भवत्विन्द्रभूति यस्यानाप्तः सूर्यस्य भजामो भरे भरे वृत्रः सुष्मो अस्ति वृषन्तमः सखीभिस्त्रेभिरेवैर्मरुत्वान्नो भवत्विन्द्रभूति जीवोनयस्य नेतसो दुःखानाः पन्थासो यन्ति तमसा परीताः तरद्वेषाः सादहिः पौंस्येभिर्मरुत्वान्नो भवत्विन्द्रभूति सो अङ्गीरोभिरङ्गीरस्तमो भूद्वृषा वृषाभिः सखेभिः सखासान् ऋग्भिर्ऋग्भिघातभिर्ज्येष्ठो मरुत्वान्नो भवत्विन्द्रभूति तदोनुभिर्न रुद्रेभिर्ऋग्भा दृढाह्ये साधक्वा अमित्रान् समीने विश्वभस्यानि दूर्वन् मरुत्वान्नो भवत्विन्द्र
समन्युमे समदानस्य कर्तास्माकेभिर्नृभिः सूर्यम् सनत् अस्मिन्नहंस सत्त्वादिः पुनहोतो मरुत्वान्नो भवत्विन्द्रभूति तमोदयो रणयन् शूरधातौ तम् क्षेमस्य क्षितयः कृण्वतत्रा सविश्वस्य करुणस्य सयेको मरुत्वान्नो भवत्विन्द्रभूति समप्सन्दसवसवोत्सवेषु नरो नरमवसेतम् धनाय सो अन्धे चित्तमसिज्योतिर्विदन् मरुत्वान्नो भवत्विन्द्रभूति स संज्ञेन यमतिव्राधातस्य स दक्षिणे सङ्गृभीता कृतानि स कीरिणाधिस्सनीता धनानि मरुत्वान्नो भवत्विन्द्रभूति सद्ग्रामेभिः सनीता सरसेभिर्विदे विश्वाभिः कृष्टिभिर्वा अभद्य स्वपुंस्येभिरभिभूरसस्येर्मरुत्वान्नो भवत्विन्द्रभूति सद्ग्रामिभिर्यः समजातिमीढेजामिभिर्वा पुरुहूतयेवैः अपान्तोकस्य तनयस्य जेठे मरुत्वान्नो भवत्विन्द्रभूति सर्वज्रवृद्धस्य भीममुग्रः सहस्रजेताः स्वतनीथरुद्भा सम्प्रीषो न समसा पाञ्चजन्यो मरुत्वान्नो भवत्विन्द्रभूति तस्य वज्रः क्रन्दति स्म स्वर्गादिवोरत्रेतो रवतस्मिवान् संसजन्ते धनयस्तम् धनानि मरुत्वान्नो भवत्विन्द्रभूति यस्याजस्त्रम् समधामानमुक्तम् पारिभुजद्रोदसी विश्वदस्ति सपारिषत्क्रतुभिर्मन्दसानो मरुत्वान्नो भवत्विन्द्रभूति न यस्य देवदेवतानमर्ता आपश्च न सवसो अन्तमापुः स प्ररिक्वात्पक्षसाक्ष्मो दिवश्च मरुत्वान्नो भवत्विन्द्रभूति रोहिच्छावा सुमनम् सुर्ललामीर्जुक्षाराय रुद्राश्वस्य बृहन्मन्दम् बिभ्राति दोर्षसमम् मन्त्राजीकेतनाभूषेषु भिक्षु एतत्यत्त इन्द्रविष्णुभुक्तम् वारागिरा अभिगृह्णन्ति राधाः रुद्राश्वपृष्टिभिरम्भरेणः सह देवो भयमानः सुराधाः तस्योऽंशुन्योंश्च पुरुहोदयेवैर्हत्वा पृथिव्याम् सर्वाणि वर्हीत् स नक्षेत्रम् सखिभिस्त्रिज्ञेभिः सरसूर्यम् सनातमः सुभद्राः विश्वाहेन्द्रो अधिवक्तानो अस्तपरिकृतास्तनुयामवाजम् तन्नो मित्रो वरुणो मामहङ्गादे निश्चिन्दः पृथिवी उदयो